श्री एकादश मुखी हनुमत कवच श्री गणेशाय नमः। लोपा मुद्रा उवाच कुंभोद्भवदया सिंधु श्रुतं हनुमतः परं यंत्रमंत्रादिकं सर्वं त्वन मुखोदीरितं मया दयां कुरु मयि प्राण नाथ वेदितुमुत्सहे। कवचं वायुपुत्रस्य एकादशमुखात्मनः इत्येवं वचनं श्रुत्वा प्रियायाः प्रश्नयान्वितं वक्तुं प्रचक्रमे तत्र लोपा मुद्रां प्रति प्रभुः। अगस्त्य उवाच नमस्कृत्वा रामदूतां हनुमन्तं महामतिं ब्रह्म प्रोक्तं तु कवचं शृणु सुन्दरि सादरं सनन्दनाय सुमुहच्च चतुराननभासितं कवचं कामदं दिव्यं रक्षः कुलनिबर्हणं सर्वसंपत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे। ओम अस्य श्री कवचस्येकादश वक्त्रस्य धीमतः हनुमत स्तुति मंत्रस्य सनंदन ऋषिः स्मृतः। प्रसन्नात्मा हनुमाश्च देवता परिकीर्तिता छंदोनुष्टुप समाख्यातं बीजं वायुसुतस्तथा मुख्यः प्राणः शक्तिरिति विनियोगः प्रकीर्तितः। सर्वकामार्थ सिद्ध्यर्थं जप एव मुदीरयेत्। ओम स्फ्रें बीजं शक्तिधृक पातु शिरो मे पवनात्मजः। क्रौं बीजात्मा नयनयोः पातु मां वानरेश्वरः। शं बीजरूपः कर्णौ मे सेताशोक विनाशनः। ग्लौं बीजवाच्यो नासां मे लक्ष्मण प्राणदायकः। वं बीजार्थश्च कंठं मे पातु चाक्षयकारकः। एं बीजवाच्यो हृदयं पातु मे कपिनायकः। वं बीजकीर्तितः पातु बाहो मे चाञ्जनीसुतः। ह्रां बीजो राक्षसेन्द्रस्य दर्पः पातु चोदरं। ऋषां बीजमयो मध्यं पातु लंका विदाहकः। ह्रीं बीजधरः पातु गुह्यं देवेन्द्रवन्दितः। रं बीजात्मा सदा पातु चोरो वार्धिलङ्घनः। सुग्रीवसचिवः पातु जानुनी मे मनोजवः। पादौ पादतले पातु द्रोणाचलधरो हरिः। आपादमस्तकं पातु रामदूतो महाबलः। पूर्वे वानरवक्त्रो माग्नेय्यां क्षत्रियान्तकृतं। दक्षिणे नारसिंहस्तु नैऋत्यां गणनायकः। वारुण्यां दिशि मामव्यात् खगवक्त्रो हरीश्वरः। वायव्यां भैरवमुखः कौबेर्यां पातु मां सदा। क्रोडास्यः पातु मां नित्यं मेषान्यां रुद्ररूपदृकं। ऊर्ध्वं हयाननः पातु गुह्याधः सुमुखस्तथा। रामास्यः पातु सर्वत्र सौम्यरूपो महाभुजः। इत्येवं रामदूतस्य कवचं यः पठेत् सदा एकादशमुखस्येतद् गोप्यं वैकीर्तितं मया। रक्षोघ्नं कामदं सौम्यं सर्वसंपद्विधायकं पुत्रदं धनदं चोग्र शत्रुसङ्घविमर्दनं स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम्। एतत् कवचमज्ञात्वा मन्त्रसिद्धिर्न जायते। चत्वारिशत्सहस्राणि पठे शुद्धात्मको नरः। एकवारं पठे नित्यं कवचं सिद्धिदं पुमान्। द्विवारं वा त्रिवारं वा पठन्नायुष्यमाप्नुयात्। क्रमादेकादशादेवं
मावर तन जपात सुधी वर्षां ते दर्शनम साक्षा लभते नात्र संशयः यम यम चिंतयते चार्थम तम तम प्राप्नोति पुरुषः ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत् इत्येव मुक्त्वा वचनं महर्षिः तूष्णीं बभूवीं दुमुखीं निरीक्ष्य संहृष्टचित्तापि तदा तदीयं पादौ ननामाति मुदा स्वभर्तुः इति अगस्त्यसार संहितायां एकादशमुखी हनुमत कवचं श्री हनुमद्देवार्पणमस्तु। श्री गणेशाय नमः। लोपा मुद्रा उवाच कुंभोद्भवदया सिंधु श्रुतं हनुमतः परं यंत्रमंत्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राण नाथ वेदितुमुत्सहे कवचं वायुपुत्रस्य एकादशमुखात्मनः इत्येवं वचनं श्रुत्वा प्रियायाः प्रश्नयान्वितं वक्तुं प्रचक्रमे तत्र लोपा मुद्रां प्रति प्रभुः अगस्त्य उवाच नमस्कृत्वा रामदूतां हनुमन्तं महामतिं ब्रह्म प्रोक्तं तु कवचं शृणु सुन्दरि सादरं सनन्दनाय सुमुहच्च चतुराननभासितं कवचं कामदं दिव्यं रक्षः कुलनिबर्हणं सर्वसंपत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे ओम अस्य श्री कवचस्येकादश वक्त्रस्य धीमतः हनुमत स्तुतिमंत्रस्य सनन्दन ऋषिः स्मृतः प्रसन्नात्मा हनुमाश्च देवता परिकीर्तिता छन्दोनुष्टुप् समाख्यातं बीजं वायुसुतस्तथा मुख्यः प्राणः शक्तिरिति विनियोगः प्रकीर्तितः सर्वकामार्थ सिद्ध्यर्थं जप एव मुदीरयेत् ओम स्फ्रें बीजं शक्तिधृक पातु शिरो मे पवनात्मजः क्रौं बीजात्मा नयनयोः पातु मां वानरेश्वरः संबीजरूपः कर्णौ मे सीताशोकविनाशनः ग्लौं बीजवाच्यो नासां मे लक्ष्मणप्राणदायकः वं बीजार्थश्च कण्ठं मे पातु चाक्षयकारकः ऐं बीजवाच्यो हृदयं पातु मे कपिनायकः वं बीजकीर्तितः पातु बाहो मे चाञ्जनीसुतः ह्रां बीजो राक्षसेन्द्रस्य दर्पः पातु चोदरं ऋषां बीजमयो मध्यं पातु लंका विदाहकः ह्रीं बीजधरः पातु गुह्यं देवेन्द्रवन्दितः रं बीजात्मा सदा पातु चोरो वार्धिलङ्घनः सुग्रीव सचिवः पातु जानुनी मे मनोजवः पादौ पादतले पातु द्रोणाचलधरो हरिः आपादमस्तकं पातु रामदूतो महाबलः पूर्वे वानरवक्त्रो माग्नेय्यां क्षत्रियान्तकृतं दक्षिणे नारसिंहस्तु नैऋत्यां गणनायकः वारुण्यां दिशि मामव्यात् खगवक्त्रो हरीश्वरः वायव्यां भैरवमुखः कौबेर्यां पातु मां सदा क्रोडास्यः पातु मां नित्यं मेषान्यां रुद्ररूपदृकं ऊर्ध्वं हयाननः पातु गुह्याधः सुमुखस्तथा रामास्यः पातु सर्वत्र सौम्यरूपो महाभुजः इत्येवं रामदूतस्य कवचं यः पठेत् सदा एकादशमुखस्येतद् गोप्यं वैकीर्तितं मया
रक्षोग्नम कामदम सौम्यम सर्व संपद विधायक पुत्रदम धनदम चोग्र शत्रु संघ विमर्दनम स्वर्गापवर्गदम दिव्यम चिंतितार्थ प्रदम शुभम एतत् कवचम ज्ञात्वा मंत्र सिद्धिर्न जायते चत्वारिशत् सहस्राणि पठे शुद्धात्मको नरः एकवारं पठे नित्यं कवचं सिद्धिदं पुमान् द्विवारं वा त्रिवारं वा पठन्नायुष्यमाप्नुयात् क्रमादेकादशादेव मावरतन जपात् सुधीः वर्षान्ते दर्शनं साक्षा लभते नात्र संशयः यम यम चिंतयते चार्थं तं तं प्राप्नोति पुरुषः ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत् इत्येव मुक्त्वा वचनं महर्षिस्तूष्णीं बभूवें दुमुखीं निरीक्ष्य संहृष्टचित्तापि तदा तदीयं पादौ ननामाति मुदा श्वभर्तुः इति अगस्त्यसार संहितायां एकादशमुखी हनुमत कवचम श्री हनुमद्देवार्पणमस्तु श्री गणेशाय नमः। लोपा मुद्रा उवाच कुंभोद्भवदया सिंधु श्रुतं हनुमतः परं यंत्रमंत्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राण नाथ वेदितुमुत्सहे कवचं वायुपुत्रस्य एकादशमुखात्मनः इत्येवं वचनं श्रुत्वा प्रियायाः प्रश्नयान्वितं वक्तुं प्रचक्रमे तत्र लोपा मुद्रां प्रति प्रभुः अगस्त्य उवाच नमस्कृत्वा रामदूतां हनुमन्तं महामतिं ब्रह्म प्रोक्तं तु कवचं शृणु सुन्दरि सादरं सनन्दनाय सुमुहच्च चतुराननभासितं कवचं कामदं दिव्यं रक्षः कुलनिबर्हणं सर्वसंपत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे ओम अस्य श्री कवचस्येकादश वक्त्रस्य धीमतः हनुमत स्तुतिमंत्रस्य सनंदन ऋषिः स्मृतः प्रसन्नात्मा हनुमाश्च देवता परिकीर्तिता छन्दोनुष्टुप् समाख्यातं बीजं वायुसुतस्तथा मुख्यः प्राणः शक्तिरिति विनियोगः प्रकीर्तितः सर्वकामार्थ सिद्ध्यर्थं जप एव मुदीरयेत् ओम स्फ्रें बीजं शक्तिधृक पातु शिरो मे पवनात्मजः क्रौं बीजात्मा नयनयोः पातु मां वानरेश्वरः संबीजरूपः कर्णौ मे सेताशोक विनाशनः ग्लौं बीजवाच्यो नासां मे लक्ष्मण प्राणदायकः वं बीजार्थश्च कंठं मे पातु चाक्षयकारकः एं बीजवाच्यो हृदयं पातु मे कपिनायकः वं बीजकीर्तितः पातु बाहो मे चाञ्जनी सुतः ह्रां बीजो राक्षसेन्द्रस्य दर्पः पातु चोदरं ऋषाहं बीजमयो मध्यं पातु लंका विदाहकः ह्रीं बीजधरः पातु गुह्यं देवेन्द्रवन्दितः रं बीजात्मा सदा पातु चोरो वार्धिलङ्घनः सुग्रीव सचिवः पातु जानुनी मे मनोजवः पादौ पादतले पातु द्रोणाचलधरो हरिः आपादमस्तकं पातु रामदूतो महाबलः पूर्वे वानरवक्त्रो माग्नेय्यां क्षत्रियां तक्रतां दक्षिणे नारसिंहस्तु नैऋत्यां गणनायकः
वारुण्यां दिशि मामव्यात् खगवक्त्रो हरीश्वरः वायव्यां भैरवमुखः कौबेर्यां पातु मां सदा क्रोडास्यः पातु मां नित्यं मेषान्यां रुद्ररूपद्रिक ऊर्ध्वं हयाननः पातु गुह्याधः सुमुखस्तथा रामास्यः पातु सर्वत्र सौम्यरूपो महाभुजः। इत्येवं रामदूतस्य कवचं यः पठेत् सदा एकादशमुखस्येतद् गोप्यं वैकीर्तितं मया रक्षोघ्नं कामदं सौम्यं सर्वसंपदविधायकं पुत्रदं धनदं चोग्रं शत्रुसंघविमर्दनं स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम्। एतत् कवचमज्ञात्वा मंत्रसिद्धिर्न जायते चत्वारिशत्सहस्राणि पठे शुद्धात्मको नरः एकवारं पठे नित्यं कवचं सिद्धिदं पुमान् द्विवारं वा त्रिवारं वा पठन्नायुष्यमाप्नुयात्। क्रमादेकादशादेव मावरतन जपात् सुधीः वर्षां ते दर्शनं साक्षा लभते नात्र संशयः। यम यम चिन्तयते चार्थं तं तं प्राप्नोति पुरुषः ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत्। इत्येवमुक्त्वा वचनं महर्षिस्तूष्णीं बभूवें दुमुखीं निरीक्ष्य संहृष्टचित्तापि तदा तदीयं पादौ ननामाति मुदा स्वभर्तुः। इति अगस्त्यसारसंहितायाम् एकादशमुखी हनुमत्कवचं श्रीहनुमद्देवार्पणमस्तु। श्रीगणेशाय नमः। लोपामुद्रा उवाच कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राण नाथ वेदितुमुत्सहे। कवचं वायुपुत्रस्य एकादशमुखात्मनः। इत्येवं वचनं श्रुत्वा प्रियायाः प्रश्नयान्वितं वक्तुं प्रचक्रमे तत्र लोपामुद्रां प्रति प्रभुः। अगस्त्य उवाच नमस्कृत्वा रामदूतां हनुमन्तं महामतिं ब्रह्म प्रोक्तं तु कवचं शृणु सुन्दरि सादरं सनन्दनाय सुमुहच्च चतुराननभासितं कवचं कामदं दिव्यं रक्षः कुलनिबर्हणं सर्वसंपत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे। ओम अस्य श्री कवचस्येकादशवक्त्रस्य धीमतः हनुमतस्तुतिमन्त्रस्य सनन्दन ऋषिः स्मृतः। प्रसन्नात्मा हनुमाश्च देवता परिकीर्तिता छन्दोऽनुष्टुप् समाख्यातं बीजं वायुसुतस्तथा मुख्यः प्राणः शक्तिरिति विनियोगः प्रकीर्तितः। सर्वकामार्थसिद्ध्यर्थं जप एव मुदीरयेत्। ओं स्फ्रें बीजं शक्तिधृक पातु शिरो मे पवनात्मजः। क्रौं बीजात्मा नयनयोः पातु मां वानरेश्वरः। शं बीजरूपः कर्णौ मे सेताशोकविनाशनः। ग्लौं बीजवाच्यो नासां मे लक्ष्मण प्राणदायकः। वं बीजार्थश्च कंठं मे पातु चाक्षयकारकः। एं बीजवाच्यो हृदयं पातु मे कपिनायकः। वं बीजकीर्तितः पातु बाहो मे चाञ्जनीसुतः। ह्रां बीजो राक्षसेन्द्रस्य दर्पः पातु चोदरम्। रसाहं बीजमयो मध्यं पातु लंका विदाहकः।
रीं बीजधर हपातो गुह्यं देवेन्द्र वंदितः रं बीजात्मा सदा पातो चोरो वार्धिलंघनः सुग्रीव सचिव हपातो जानुनी मे मनोजवः पादौ पादतले पातो द्रोणाचलधरो हरिः आपादमस्तकं पातु रामदूतो महाबलः पूर्वे वानरवक्त्रो माग्नेयां क्षत्रियां तक्रतां दक्षिणे नारसिंहस्तु नैऋत्यां गणनायकः वारुण्यां दिशि मामव्यात् खगवक्त्रो हरीश्वरः वायव्यां भैरवमुखः कौबेर्यां पातु मां सदा क्रोडास्यः पातु मां नित्यं मेषान्यां रुद्ररूपद्रिकं ऊर्ध्वं हयाननः पातु गुह्याधः सुमुखस्तथा रामास्यः पातु सर्वत्र सौम्यरूपो महाभुजः इत्येवं रामदूतस्य कवचं यः पठेत् सदा एकादशमुखस्येतद् गोप्यं वैकीर्तितं मया रक्षोघ्नं कामदं सौम्यं सर्वसंपदविधायकं पुत्रदं धनदं चोग्रं शत्रुसंघविमर्दनं स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभं एतत् कवचमज्ञात्वा मंत्रसिद्धिर्न जायते चत्वारिशत्सहस्राणि पठे शुद्धात्मको नरः एकवारं पठे नित्यं कवचं सिद्धिदं पुमान् द्विवारं वा त्रिवारं वा पठन्नायुष्यमाप्नुयात् क्रमादेकादशादेव मावरतन जपात् सुधीः वर्षान्ते दर्शनं साक्षा लभते नात्र संशयः यम यम चिंतयते चार्थं तं तं प्राप्नोति पुरुषः ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत् इत्येवमुक्त्वा वचनं महर्षिः तूष्णीं बभूवें दुमुखीं निरीक्ष्य संहृष्टचित्तापि तदा तदीयं पादौ ननामाति मुदा स्वभरतुः इति अगस्त्यसार संहितायां एकादशमुखी हनुमत कवचं श्री हनुमद्देवार्पणमस्तु श्री गणेशाय नमः। लोपामुद्रा उवाच कुंभोद्भवदया सिंधो श्रुतं हनुमतः परं यंत्रमंत्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राण नाथ वेदितुमुत्सहे कवचं वायुपुत्रस्य एकादशमुखात्मनः इत्येवं वचनं श्रुत्वा प्रियायाः प्रश्नयान्वितं वक्तुं प्रचक्रमे तत्र लोपामुद्रां प्रति प्रभुः अगस्त्य उवाच नमस्कृत्वा रामदूतां हनुमन्तं महामतिं ब्रह्म प्रोक्तं तु कवचं शृणु सुन्दरि सादरं सनन्दनाय सुमुहच्च चतुराननभासितं कवचं कामदं दिव्यं रक्षः कुलनिबर्हणं सर्वसंपत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे ओम अस्य श्री कवचस्येकादश वक्त्रस्य धीमतः हनुमत स्तुति मंत्रस्य सनंदन ऋषिः स्मृतः प्रसन्नात्मा हनुमाश्च देवता परिकीर्तिता छन्दोनुष्टुप् समाख्यातं बीजं वायुसुतस्तथा मुख्यः प्राणः शक्तिरिति विनियोगः प्रकीर्तितः सर्वकामार्थ सिद्ध्यर्थं जप एव मुदीरयेत् ओम स्फ्रें बीजं शक्तिधृका पातु शिरो मे पवनात्मजः क्रौं बीजात्मा नयनयोः पातु मां वानरेश्वरः
संबीज रूपः कर्णौ मेषेताशोक विनाशनः ग्लौं बीजवाच्यो नासां मे लक्ष्मण प्राणदायकः वं बीजार्थश्च कंठं मे पातु चाक्षयकारकः एं बीजवाच्यो हृदयं पातु मे कपिनायकः वं बीजकीर्तितः पातु बाहो मे चांजनी सुतः ह्रां बीजो राक्षसेन्द्रस्य दर्पः पातु चोदरं रसाहं बीजमयो मध्यं पातु लंका विदाहकः ह्रीं बीजधरः पातु गुह्यं देवेन्द्रवन्दितः रं बीजात्मा सदा पातु चोरो वार्धिलङ्घनः सुग्रीवसचिवः पातु जानुनी मे मनोजवः पादौ पादतले पातु द्रोणाचलधरो हरिः आपादमस्तकं पातु रामदूतो महाबलः पूर्वे वानरवक्त्रो माग्नेयां क्षत्रियां तक्रतां दक्षिणे नारसिंहस्तु नैऋत्यां गणनायकः वारुण्यां दिशि मामव्यात् खगवक्त्रो हरीश्वरः वायव्यां भैरवमुखः कौबेर्यां पातु मां सदा क्रोडास्यः पातु मां नित्यं मेषान्यां रुद्ररूपद्रिकं ऊर्ध्वं हयाननः पातु गुह्याधः सुमुखस्तथा रामास्यः पातु सर्वत्र सौम्यरूपो महाभुजः इत्येवं रामदूतस्य कवचं यः पठेत् सदा एकादशमुखस्येतद् गोप्यं वैकीर्तितं मया रक्षोघ्नं कामदं सौम्यं सर्वसम्पद्विधायकं पुत्रदं धनदं चोग्र शत्रुसङ्घविमर्दनं स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम् एतत् कवचमज्ञात्वा मन्त्रसिद्धिर्न जायते चत्वारिशत्सहस्राणि पठे शुद्धात्मको नरः एकवारं पठे नित्यं कवचं सिद्धिदं पुमान् द्विवारं वा त्रिवारं वा पठन्नायुष्यमाप्नुयात् क्रमादेकादशादेव मावरतन जपात् सुधीः वर्षान्ते दर्शनं साक्षा लभते नात्र संशयः यं यं चिन्तयते चार्थं तं तं प्राप्नोति पुरुषः ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत् इत्येवमुक्त्वा वचनं महर्षिस्तूष्णीं बभूवें दुमुखीं निरीक्ष्य संहृष्टचित्तापि तदा तदीयम् पादौ ननामाति मुदा स्वभर्तुः इति अगस्त्यसारसंहितायाम् एकादशमुखी हनुमत्कवचं श्रीहनुमद्देवार्पणमस्तु श्रीगणेशाय नमः लोपामुद्रा उवाच कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वम् त्वन्मुखोदीरितं मया दयां कुरु मयि प्राण नाथ वेदितुमुत्सहे कवचं वायुपुत्रस्य एकादशमुखात्मनः इत्येवं वचनं श्रुत्वा प्रियायाः प्रश्नयान्वितं वक्तुं प्रचक्रमे तत्र लोपामुद्रां प्रति प्रभुः अगस्त्य उवाच नमस्कृत्वा रामदूतां हनुमन्तं महामतिं ब्रह्म प्रोक्तं तु कवचं शृणु सुन्दरि सादरं सनन्दनाय सुमुहच्च चतुराननभासितं कवचं कामदं दिव्यं रक्षः कुलनिबर्हणं सर्वसम्पत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे ओम अस्य श्रीकवचस्येकादशवक्त्रस्य धीमतः
हनुमतस्तुति मंत्रस्य सनंदन ऋषि स्मृतः प्रसन्नात्मा हनुमाश्च देवता परिकीर्तिता छंदोनुष्टुप समाख्यातम बीजम वायुसुतस्तथा मुख्यः प्राणः शक्तिरिति विनियोगः प्रकीर्तितः सर्वकामार्थ सिद्ध्यर्थम् जप एव मुदीरयेत् ओम स्फ्रें बीजम शक्तिधृका पातु शिरो मे पवनात्मजः क्रौं बीजात्मा नयनयोः पातु मां वानरेश्वरः शं बीजरूपः कर्णौ मे सेताशोक विनाशनः ग्लौं बीजवाच्यो नासां मे लक्ष्मण प्राणदायकः वं बीजार्थश्च कंठं मे पातु चाक्षयकारकः एं बीजवाच्यो हृदयं पातु मे कपिनायकः वं बीजकीर्तितः पातु बाहो मे चांजनी सुतः ह्रां बीजो राक्षसेन्द्रस्य दर्पः पातु चोदरं रसाहं बीजमयो मध्यं पातु लंका विदाहकः ह्रीं बीजधरः पातु गुह्यं देवेन्द्रवन्दितः रं बीजात्मा सदा पातु चोरो वार्धिलंघनः सुग्रीव सचिवः पातु जानुनी मे मनोजवः पादौ पादतले पातु द्रोणाचलधरो हरिः आपादमस्तकं पातु रामदूतो महाबलः पूर्वे वानरवक्त्रो माग्नेयां क्षत्रियां तक्रतां दक्षिणे नारसिंहस्तु नैऋत्यां गणनायकः वारुण्यां दिशि मामव्यात् खगवक्त्रो हरीश्वरः वायव्यां भैरवमुखः कौबेर्यां पातु मां सदा क्रोडास्यः पातु मां नित्यं मेषान्यां रुद्ररूपद्रिकं ऊर्ध्वं हयाननः पातु गुह्याधः सुमुखस्तथा रामास्यः पातु सर्वत्र सौम्यरूपो महाभुजः इत्येवं रामदूतस्य कवचं यः पठेत् सदा एकादशमुखस्येतद् गोप्यं वैकीर्तितं मया रक्षोघ्नं कामदं सौम्यं सर्वसंपदविधायकं पुत्रदं धनदं चोग्रं शत्रुसंघविमर्दनं स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम् एतत् कवचमज्ञात्वा मंत्रसिद्धिर्न जायते चत्वारिशत्सहस्राणि पठे शुद्धात्मको नरः एकवारं पठे नित्यं कवचं सिद्धिदं पुमान् द्विवारं वा त्रिवारं वा पठन्नायुष्यमाप्नुयात् क्रमादेकादशादेव मावरतन जपात् सुधीः वर्षां ते दर्शनं साक्षा लभते नात्र संशयः यम यम चिन्तयते चार्थं तं तं प्राप्नोति पुरुषः ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत् इत्येवमुक्त्वा वचनं महर्षिः तूष्णीं बभूवें दुमुखीं निरीक्ष्य संहृष्टचित्तापि तदा तदीयं पादौ ननामाति मुदा स्वभर्तुः इति अगस्त्यसार संहितायां एकादशमुखी हनुमत्कवचं श्रीहनुमद्देवार्पणमस्तु श्रीगणेशाय नमः लोपामुद्रा उवाच कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राण नाथ वेदितुमुत्सहे कवचं वायुपुत्रस्य एकादशमुखात्मनः इत्येवं वचनं श्रुत्वा प्रियायाः प्रश्नयान्वितं
वक्तुं प्रचक्रमे तत्र लोपा मुद्रां प्रति प्रभुः। अगस्त्य उवाच नमस्कृत्वा रामदूतां हनुमन्तं महामतिं ब्रह्म प्रोक्तं तु कवचं शृणु सुन्दरि सादरं सनन्दनाय सुमुहच्च चतुराननभासितं कवचं कामदं दिव्यं रक्षः कुलनिबर्हणं सर्वसंपत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे। ओम अस्य श्री कवचस्येकादशवक्त्रस्य धीमतः हनुमतस्तुतिमन्त्रस्य सनन्दन ऋषिः स्मृतः। प्रसन्नात्मा हनुमाश्च देवता परिकीर्तिताम् छन्दोऽनुष्टुप् समाख्यातम् बीजं वायुसुतस्तथा मुख्यः प्राणः शक्तिरिति विनियोगः प्रकीर्तितः। सर्वकामार्थसिद्ध्यर्थं जप एव मुदीरयेत्। ॐ स्फ्रें बीजं शक्तिधृक पातु शिरो मे पवनात्मजः। क्रौं बीजात्मा नयनयोः पातु मां वानरेश्वरः। शं बीजरूपः कर्णौ मे सीताशोकविनाशनः। ग्लौं बीजवाच्यो नासां मे लक्ष्मणप्राणदायकः। वं बीजार्थश्च कण्ठं मे पातु चाक्षयकारकः। ऐं बीजवाच्यो हृदयं पातु मे कपिनायकः। वं बीजकीर्तितः पातु बाहो मे चाञ्जनीसुतः। ह्रां बीजो राक्षसेन्द्रस्य दर्पः पातु चोदरम्। ऋषाहं बीजमयो मध्यं पातु लंका विदाहकः। ह्रीं बीजधरः पातु गुह्यं देवेन्द्रवन्दितः। रं बीजात्मा सदा पातु चोरो वार्धिलङ्घनः। सुग्रीवसचिवः पातु जानुनी मे मनोजवः। पादौ पादतले पातु द्रोणाचलधरो हरिः। आपादमस्तकं पातु रामदूतो महाबलः। पूर्वे वानरवक्त्रो माग्नेय्यां क्षत्रियां तत्कृतं। दक्षिणे नारसिंहस्तु नैऋत्यां गणनायकः। वारुण्यां दिशि मामव्यात् खगवक्त्रो हरीश्वरः। वायव्यां भैरवमुखः कौबेर्यां पातु मां सदा। क्रोडास्यः पातु मां नित्यं मेषान्यां रुद्ररूपधृकं। ऊर्ध्वं हयाननः पातु गुह्याधः सुमुखस्तथा। रामास्यः पातु सर्वत्र सौम्यरूपो महाभुजः। इत्येवं रामदूतस्य कवचं यः पठेत् सदा एकादशमुखस्येतद् गोप्यं वैकीर्तितं मया। रक्षोघ्नं कामदं सौम्यं सर्वसम्पद्विधायकं पुत्रदं धनदं चोग्र शत्रुसङ्घविमर्दनं स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम्। एतत् कवचमज्ञात्वा मन्त्रसिद्धिर्न जायते। चत्वारिशत्सहस्राणि पठे शुद्धात्मको नरः। एकवारं पठे नित्यं कवचं सिद्धिदं पुमान्। द्विवारं वा त्रिवारं वा पठन्नायुष्यमाप्नुयात्। क्रमादेकादशादेव मावरतन जपात् सुधीः। वर्षां ते दर्शनं साक्षा लभते नात्र संशयः। यं यं चिन्तयते चार्थं तं तं प्राप्नोति पुरुषः। ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत्। इत्येवमुक्त्वा वचनं महर्षिस्तूष्णीं बभूवें दुमुखीं निरीक्ष्य संहृष्टचित्तापि तदा तदीयम् पादौ ननामाति मुदा श्वभर्तुः। इति अगस्त्यसारसंहितायां
एकादशमुखी हनुमत कवचम श्री हनुमत देवार्पणमस्तु। श्री गणेशाय नमः। लोपामुद्रा उवाच कुंभोद्भवदया सिंधु श्रुतं हनुमतः परं यंत्रमंत्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राण नाथ वेदितुमुत्सहे कवचं वायुपुत्रस्य एकादशमुखात्मनः। इत्येवं वचनं श्रुत्वा प्रियायाः प्रश्नयान्वितं वक्तुं प्रचक्रमे तत्र लोपामुद्रां प्रति प्रभुः। अगस्त्य उवाच नमस्कृत्वा रामदूतां हनुमन्तं महामतिं ब्रह्म प्रोक्तं तु कवचं शृणु सुन्दरि सादरं सनन्दनाय सुमुहच्च चतुराननभासितं कवचं कामदं दिव्यं रक्षः कुलनिबर्हणं सर्वसंपत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे। ओम अस्य श्री कवचस्येकादशवक्त्रस्य धीमतः हनुमतस्तुतिमन्त्रस्य सनन्दन ऋषिः स्मृतः। प्रसन्नात्मा हनुमाश्च देवता परिकीर्तितां छन्दोऽनुष्टुप् समाख्यातं बीजं वायुसुतस्तथा मुख्यः प्राणः शक्तिरिति विनियोगः प्रकीर्तितः। सर्वकामार्थसिद्ध्यर्थं जप एव मुदीरयेत्। ओं स्फ्रें बीजं शक्तिधृक पातु शिरो मे पवनात्मजः। क्रौं बीजात्मा नयनयोः पातु मां वानरेश्वरः। शं बीजरूपः कर्णौ मे सीताशोकविनाशनः। ग्लौं बीजवाच्यो नासां मे लक्ष्मणप्राणदायकः। वं बीजार्थश्च कण्ठं मे पातु चाक्षयकारकः। ऐं बीजवाच्यो हृदयं पातु मे कपिनायकः। वं बीजकीर्तितः पातु बाहो मे चाञ्जनीसुतः। ह्रां बीजो राक्षसेन्द्रस्य दर्पः पातु चोदरं। ऋषां बीजमयो मध्यं पातु लंका विदाहकः। ह्रीं बीजधरः पातु गुह्यं देवेन्द्रवन्दितः। रं बीजात्मा सदा पातु चोरो वार्धिलङ्घनः। सुग्रीवसचिवः पातु जानुनी मे मनोजवः। पादौ पादतले पातु द्रोणाचलधरो हरिः। आपादमस्तकं पातु रामदूतो महाबलः। पूर्वे वानरवक्त्रो माग्नेय्यां क्षत्रियान्तकृतं दक्षिणे नारसिंहस्तु नैऋत्यां गणनायकः। वारुण्यां दिशि मामव्यात् खगवक्त्रो हरीश्वरः। वायव्यां भैरवमुखः कौबेर्यां पातु मां सदा। क्रोडास्यः पातु मां नित्यं मेषान्यां रुद्ररूपधृकं। ऊर्ध्वं हयाननः पातु गुह्याधः सुमुखस्तथा। रामास्यः पातु सर्वत्र सौम्यरूपो महाभुजः। इत्येवं रामदूतस्य कवचं यः पठेत् सदा एकादशमुखस्येतद् गोप्यं वैकीर्तितं मया। रक्षोघ्नं कामदं सौम्यं सर्वसंपद्विधायकं पुत्रदं धनदं चोग्र शत्रुसङ्घविमर्दनं स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम्। एतत् कवचमज्ञात्वा मन्त्रसिद्धिर्न जायते। चत्वारिशत्सहस्राणि पठे शुद्धात्मको नरः। एकवारं पठे नित्यं कवचं सिद्धिदं पुमान्। द्विवारं वा त्रिवारं वा पठन्नायुष्यमाप्नुयात्।
क्रमादेकादशादेवां मावरतन जपात्सुधीः वर्षां ते दर्शनं साक्षा लभते नात्र संशयः यम यम चिंतयते चार्थं तं तं प्राप्नोति पुरुषः ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत् इत्येव मुक्त्वा वचनं महर्षिः तूष्णीं बभूवें दुमुखीं निरीक्ष्यं संहृष्टचित्तापि तदा तदीयं पादौ ननामाति मुदा स्वभर्तुः इति अगस्त्यसारसंहितायाम् एकादशमुखी हनुमत्कवचं श्रीहनुमद्देवार्पणमस्तु श्रीगणेशाय नमः लोपामुद्रा उवाच कुंभोद्भवदया सिंधु श्रुतं हनुमतः परं यंत्रमंत्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राण नाथ वेदितुमुत्सहे कवचं वायुपुत्रस्य एकादशमुखात्मनः इत्येवं वचनं श्रुत्वा प्रियायाः प्रश्नयान्वितं वक्तुं प्रचक्रमे तत्र लोपामुद्रां प्रति प्रभुः अगस्त्य उवाच नमस्कृत्वा रामदूतां हनुमन्तं महामतिं ब्रह्म प्रोक्तं तु कवचं शृणु सुन्दरि सादरं सनन्दनाय सुमुहच्च चतुराननभासितं कवचं कामदं दिव्यं रक्षः कुलनिबर्हणं सर्वसंपत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे ओम अस्य श्रीकवचस्येकादशवक्त्रस्य धीमतः हनुमत्स्तुतिमन्त्रस्य सनन्दन ऋषिः स्मृतः प्रसन्नात्मा हनुमाश्च देवता परिकीर्तिता छन्दोऽनुष्टुप् समाख्यातं बीजं वायुसुतस्तथा मुख्यः प्राणः शक्तिरिति विनियोगः प्रकीर्तितः सर्वकामार्थसिद्ध्यर्थं जप एव मुदीरयेत् ॐ स्फ्रें बीजं शक्तिधृका पातु शिरो मे पवनात्मजः क्रौं बीजात्मा नयनयोः पातु मां वानरेश्वरः शं बीजरूपः कर्णौ मे सीताशोकविनाशनः ग्लौं बीजवाच्यो नासां मे लक्ष्मणप्राणदायकः वं बीजार्थश्च कण्ठं मे पातु चाक्षयकारकः ऐं बीजवाच्यो हृदयं पातु मे कपिनायकः वं बीजकीर्तितः पातु बाहो मे चाञ्जनीसुतः ह्रां बीजो राक्षसेन्द्रस्य दर्पः पातु चोदरं ऋषाहं बीजमयो मध्यं पातु लंका विदाहकः ह्रीं बीजधरः पातु गुह्यं देवेन्द्रवन्दितः रं बीजात्मा सदा पातु चोरो वार्धिलङ्घनः सुग्रीवसचिवः पातु जानुनी मे मनोजवः पादौ पादतले पातु द्रोणाचलधरो हरिः आपादमस्तकं पातु रामदूतो महाबलः पूर्वे वानरवक्त्रो मां आग्नेय्यां क्षत्रियान्तकृतं दक्षिणे नारसिंहस्तु नैऋत्यां गणनायकः वारुण्यां दिशि मामव्यात् खगवक्त्रो हरीश्वरः वायव्यां भैरवमुखः कौबेर्यां पातु मां सदा क्रोडास्यः पातु मां नित्यं मेषान्यां रुद्ररूपद्रिकं ऊर्ध्वं हयाननः पातु गुह्याधः सुमुखस्तथा रामास्यः पातु सर्वत्र सौम्यरूपो महाभुजः इत्येवं रामदूतस्य कवचं यः पठेत् सदा एकादशमुखस्येतद्
गोप्यम वैकीर्तितम मयां रक्षोग्नम कामदम सौम्यम सर्वसंपद विधायकम पुत्रदम धनदम चोग्रम शत्रु संघ विमर्दनम स्वर्गापवर्गदम दिव्यम चिंतितार्थ प्रदम शुभम एतत् कवचम ज्ञात्वा मंत्र सिद्धिर्न जायते चत्वारिशत् सहस्राणि पठे शुद्धात्मको नरः एकवारं पठे नित्यं कवचं सिद्धिदं पुमान् द्विवारं वा त्रिवारं वा पठन्नायुष्यमाप्नुयात् क्रमादेकादशादेव मावरतन जपात् सुधीः वर्षान्ते दर्शनं साक्षा लभते नात्र संशयः यम यम चिंतयते चार्थं तं तं प्राप्नोति पुरुषः ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत् इत्येव मुक्त्वा वचनं महर्षिः तूष्णीं बभूवें दुमुखीं निरीक्ष्य संहृष्टचित्तापि तदा तदीयं पादौ ननामाति मुदा स्वभर्तुः इति अगस्त्यसार संहितायां एकादशमुखी हनुमत कवचम श्री हनुमद्देवार्पणमस्तु श्री गणेशाय नमः। लोपा मुद्रा उवाच कुंभोद्भवदया सिंधु श्रुतं हनुमतः परं यंत्रमंत्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राण नाथ वेदितुमुत्सहे कवचं वायुपुत्रस्य एकादशमुखात्मनः इत्येवं वचनं श्रुत्वा प्रियायाः प्रश्नयान्वितं वक्तुं प्रचक्रमे तत्र लोपा मुद्रां प्रति प्रभुः अगस्त्य उवाच नमस्कृत्वा रामदूतां हनुमन्तं महामतिं ब्रह्म प्रोक्तं तु कवचं शृणु सुन्दरि सादरं सनन्दनाय सुमुहच्च चतुराननभासितं कवचं कामदं दिव्यं रक्षः कुलनिबर्हणं सर्वसंपत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे ओम अस्य श्रीकवचस्येकादशवक्त्रस्य धीमतः हनुमतस्तुतिमन्त्रस्य सनन्दन ऋषिः स्मृतः प्रसन्नात्मा हनुमाश्च देवता परिकीर्तिता छन्दोऽनुष्टुप् समाख्यातं बीजं वायुसुतस्तथा मुख्यः प्राणः शक्तिरिति विनियोगः प्रकीर्तितः सर्वकामार्थसिद्ध्यर्थं जप एव मुदीरयेत् ओं स्फ्रें बीजं शक्तिधृक पातु शिरो मे पवनात्मजः क्रौं बीजात्मा नयनयोः पातु मां वानरेश्वरः शं बीजरूपः कर्णौ मे सीताशोकविनाशनः ग्लौं बीजवाच्यो नासां मे लक्ष्मणप्राणदायकः वं बीजार्थश्च कण्ठं मे पातु चाक्षयकारकः ऐं बीजवाच्यो हृदयं पातु मे कपिनायकः वं बीजकीर्तितः पातु बाहो मे चाञ्जनीसुतः ह्रां बीजो राक्षसेन्द्रस्य दर्पः पातु चोदरं ऋषाहं बीजमयो मध्यं पातु लंका विदाहकः ह्रीं बीजधरः पातु गुह्यं देवेन्द्रवन्दितः रं बीजात्मा सदा पातु चोरो वार्धिलङ्घनः सुग्रीवसचिवः पातु जानुनी मे मनोजवः पादौ पादतले पातु द्रोणाचलधरो हरिः आपादमस्तकं पातु रामदूतो महाबलः पूर्वे वानरवक्त्रो मां माग्नेयां क्षत्रियां तत्कृतां
दक्षिणे नारसिंहस्तु नैऋत्यां गणनायकः वारुण्यां दिशिमामव्यात् खगवक्त्रो हरीश्वरः वायव्यां भैरवमुखः कौबेर्यां पातु मां सदा क्रोडास्यः पातु मां नित्यं मेषान्यां रुद्ररूपद्रिकं ऊर्ध्वं हयाननः पातु गुह्याधः सुमुखस्तथा रामास्यः पातु सर्वत्र सौम्यरूपो महाभुजः। इत्येवं रामदूतस्य कवचं यः पठेत् सदा एकादशमुखस्येतद् गोप्यं वैकीर्तितं मया रक्षोघ्नं कामदं सौम्यं सर्वसम्पद्विधायकं पुत्रदं धनदं चोग्रं शत्रुसङ्घविमर्दनं स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम्। एतत् कवचमज्ञात्वा मन्त्रसिद्धिर्न जायते चत्वारिशत्सहस्राणि पठे शुद्धात्मको नरः एकवारं पठे नित्यं कवचं सिद्धिदं पुमान् द्विवारं वा त्रिवारं वा पठन्नायुष्यमाप्नुयात् क्रमादेकादशादेव मावरतन जपात् सुधीः वर्षां ते दर्शनं साक्षा लभते नात्र संशयः यम यम चिन्तयते चार्थं तं तं प्राप्नोति पुरुषः ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत्। इत्येवमुक्त्वा वचनं महर्षिस्तूष्णीं बभूवें दुमुखीं निरीक्ष्य संहृष्टचित्तापि तदा तदीयं पादौ ननामाति मुदा स्वभर्तुः। इति अगस्त्यसारसंहितायाम् एकादशमुखी हनुमत्कवचं श्रीहनुमद्देवार्पणमस्तु। श्रीगणेशाय नमः। लोपामुद्रा उवाच कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राण नाथ वेदितुमुत्सहे। कवचं वायुपुत्रस्य एकादशमुखात्मनः। इत्येवं वचनं श्रुत्वा प्रियायाः प्रश्नयान्वितं वक्तुं प्रचक्रमे तत्र लोपामुद्रां प्रति प्रभुः। अगस्त्य उवाच नमस्कृत्वा रामदूतां हनुमन्तं महामतिं ब्रह्म प्रोक्तं तु कवचं शृणु सुन्दरि सादरं सनन्दनाय सुमुहच्च चतुराननभासितं कवचं कामदं दिव्यं रक्षः कुलनिबर्हणं सर्वसम्पत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे। ओम अस्य श्री कवचस्येकादशवक्त्रस्य धीमतः हनुमत्स्तुतिमन्त्रस्य सनन्दन ऋषिः स्मृतः। प्रसन्नात्मा हनुमाश्च देवता परिकीर्तिता छन्दोऽनुष्टुप् समाख्यातं बीजं वायुसुतस्तथा मुख्यः प्राणः शक्तिरिति विनियोगः प्रकीर्तितः। सर्वकामार्थसिद्ध्यर्थं जप एव मुदीरयेत्। ओं स्फ्रें बीजं शक्तिधृक पातु शिरो मे पवनात्मजः क्रौं बीजात्मा नयनयोः पातु मां वानरेश्वरः। शं बीजरूपः कर्णौ मे सीताशोकविनाशनः ग्लौं बीजवाच्यो नासां मे लक्ष्मण प्राणदायकः। वं बीजार्थश्च कंठं मे पातु चाक्षयकारकः। एं बीजवाच्यो हृदयं पातु मे कपिनायकः। वं बीजकीर्तितः पातु बाहो मे चाञ्जनीसुतः। ह्रां बीजो राक्षसेन्द्रस्य दर्पः पातु चोदरम्।
रसाहं बीजमयो मध्यं पातु लंका विदाहकः रीं बीजधरः पातु गुह्यं देवेन्द्रवन्दितः रं बीजात्मा सदा पातु चोरो वार्धिलंघनः सुग्रीव सचिवः पातु जानुनीमे मनोजवः पादौ पादतले पातु द्रोणाचलधरो हरिः आपादमस्तकं पातु रामदूतो महाबलः पूर्वे वानरवक्त्रो मां माग्नेयां क्षत्रियां तक्रतां दक्षिणे नारसिंहस्तु नैऋत्यां गणनायकः वारुण्यां दिशि मामव्यात् खगवक्त्रो हरीश्वरः वायव्यां भैरवमुखः कौबेर्यां पातु मां सदा क्रोडास्यः पातु मां नित्यं मेषान्यां रुद्ररूपद्रिकं ऊर्ध्वं हयाननः पातु गुह्याधः सुमुखस्तथा रामास्यः पातु सर्वत्र सौम्यरूपो महाभुजः इत्येवं रामदूतस्य कवचं यः पठेत् सदा एकादशमुखस्येतद् गोप्यं वैकीर्तितं मया रक्षोघ्नं कामदं सौम्यं सर्वसम्पद्विधायकं पुत्रदं धनदं चोग्रं शत्रुसङ्घविमर्दनं स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम् एतत् कवचमज्ञात्वा मंत्रसिद्धिर्न जायते चत्वारिशत्सहस्राणि पठे शुद्धात्मको नरः एकवारं पठे नित्यं कवचं सिद्धिदं पुमान् द्विवारं वा त्रिवारं वा पठन्नायुष्यमाप्नुयात् क्रमादेकादशादेव मावरतन जपात् सुधीः वर्षां ते दर्शनं साक्षा लभते नात्र संशयः यम यम चिन्तयते चार्थं तं तं प्राप्नोति पुरुषः ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत् इत्येवमुक्त्वा वचनं महर्षिस्तूष्णीं बभूवें दुमुखीं निरीक्ष्य संहृष्टचित्तापि तदा तदीयं पादौ ननामाति मुदा श्वभर्तुः इति अगस्त्यसारसंहितायाम् एकादशमुखी हनुमत कवचम् श्री हनुमद्देवार्पणमस्तु।